या शुक्लाम्बरधारिणी हि सततं शोभायमाना मुदा या वीणा स्वरमाधुरीं विदधति पद्मासने राजते या देवी कविकालिदास तुलसी जिह्वाग्रवासे रता वंदे ताम हि सरस्वतीं स्वरसरिद् देवी गिरां शारदां वार्तावल्याः सम्मान्य दर्शकेन आलोक कुमारेण रचितया सरस्वती वंदनया कृतारंभाः वसंतागमनेन च हर्षोत्फुल्ले सार्वत्रिके परिवेशे वार्तावल्याः नवस्फूर्तिभरितं नवांगमादाय पुनरुपस्थिताः वयं शारदावरमंडिताः वार्तावली दर्शकाः सत्यप्रियाहं समभिवादये सर्वान् कुसुम जन्म ततो नव पल्लवाः तदनु षट्पद कोकिल कूजितम् इति यथाक्रमम् आविरभून् मधुः द्रुमवतीम् अवतीर्य वनस्थलिम् इत्येभिः मनोहारी वचोभिः कविशिरोमणिना कालिदासेन प्रकीर्तितोऽस्ति वसन्तागमः वासन्तिके अस्मिन् रम्ये वसरे वार्तावली रूपं मधुभोज्यं सज्जीकृत्य अहं सुनील जोशी नौमि प्रियप्रेक्षकान् सुमधुरास्ति सुनील भवदुक्तिः एतदनुषङ्गेण च कामयेहम् अङ्कादौ उपस्थाप्यमानं सुभाषितमपि सपद्येव प्रस्तोतुं यतो हि स्वीयोद्यमेषु कृतसङ्कल्पेन समर्पणवृत्तिकेन च भाव्यं केनचिदपि जनेन साधुक्तम् अन्यथा तु आपदां कारणमेव उपतिष्ठते परनिन्दा सुपाण्डित्यम् स्वेषु कार्येष्वनुद्यमः प्रद्वेषश्च गुणज्ञेषु पन्थानो ह्यापदां त्रयः पन्थानो ह्यापदां त्रयः दूसरों की निंदा करने में निपुणता अपने कार्य में आलस्य तथा गुण वाले व्यक्तियों से द्वेष ये तीनों ही आपत्तियों के मार्ग हैं। मास्टरी इन अब्यूजिंग अदर्स लेजी इन ओन वर्क एंड हॉस्टाइल विद वर्चुअस पीपल दीज थ्री आर द कॉजेस ऑफ मिसफॉर्च्यून परनिंदा परद्वेषाभिभूतेऽस्मि कलिकालिके वार्ता विश्वे घटनासागरस्य मंथनपूर्वकं सत्यामृतस्य गवेषणपराः वर्तन्ते वार्ताहराः तैः समाहृतं च इदमेव वृत्तनवनीतं उपस्थाप्यते अस्माभिः नित्यशः प्रवाही वार्ता माध्यमेन आसेवन्तां भवन्तः वित्तमंत्री निर्मला सीतारमण प्रास्तौत् वर्तमान वित्तवर्षीयं सामान्यम् अर्थसंकल्पपत्रम् अस्मिन् हि स्वास्थ्य समृद्धि सुरक्षार्थं कृषकाणां च लाभार्थं नाना उपायाः विहिताः जलसंकटापन्ने देशे शत जनपदानां कृते प्रशासनेन प्रवर्त्यते व्यापिनी योजना अर्थसंकल्पपत्रे प्रधानमंत्री कुसुम योजना विस्तराय सम्मतम् अनया च विंशति लक्ष प्रायाः कृषकाः सौर जलोद्वहन यंत्र स्थापनाय सौकर्यम् अवाप्स्यन्ति सामान्य अर्थसंकल्पपत्रे मध्यमाय वर्ग्याणां कृते प्रभूत सौकर्यं पञ्चलक्षमिताय वद्भिः जनैः न कश्चनापि करः प्रदेयः पञ्चतः सार्ध सप्तलक्षमिताय वद्भिः प्रतिशतं दशमितो भागः सार्ध सप्तलक्षमिताच्च दशलक्षमिताय वद्भिः जनैः प्रतिशतं पञ्चदशमितो भागः दशलक्षतः सार्ध द्वादशलक्षमिताय वद्भिश्च प्रतिशतं विंशतिमितः भागः करत्वेन प्रदेयः आगामी पञ्चवर्षावधौ संरचना क्षेत्राय शतलक्ष कोटि रूप्यकमितो राशिः निवेक्ष्यते गृहनिर्माण विशुद्ध जल स्वास्थ्य कल्याण शिक्षण संस्थान रेलस्थात्र विमानपत्तन सेचन समेषु क्षेत्रेषु विधास्यते निवेशः नवदिल्ल्यां एनसीसी इति राष्ट्रिय छात्र सेनायाः समायोजने सहभाग प्रसंगे प्रधानमंत्री नरेन्द्र मोदी प्रत्यपादयत् यद् युव प्रजासु अनुशासन दृढ संकल्प भक्तिभावानां सम्यक् अवधानाय अयं हि समर्थो मञ्चः अवसरेऽस्मिन् कला संगीत साहसिक क्रीडा प्रदर्शन पराः राष्ट्रिय छात्र सेनायाः कुशल सदस्याः पुरस्कारैः सभाजिताः
दिल्ल्यां विजयचत्वरे समायोजिते बीटिंग रिट्रीट इत्याख्ये सैन्यनिवर्तनसमायोजने सेना आरक्षक अर्धसैन्यबलानां वाद्यवृन्दैः नादमधुरस्वरसंयोजनैः संगीतमयः परिवेशः उपकल्पितः। इदानीं प्रथमवारमेव निनादितः वन्दे मातरम् इति गीतस्य वाद्यध्वनिः। राष्ट्रपति उपराष्ट्रपति प्रधानमन्त्री सहितः केन्द्रीयः समस्तमन्त्रिगणोऽपि तत्र उपातिष्ठत्। बोडो संधौ औपचारिक हस्ताक्षरणानन्तरं गुवाहाटी नगरे नेशनल डेमोक्रेटिक फ्रंट ऑफ बोडोलैंड इति संघटनस्य सार्धैक सहस्र सदस्यैः आत्मसमर्पणं विहितम्। विगत कालावधौ अष्ट संघटनानां चतुश्चत्वारिंशदधिक षट्शतैः आतंकवादिभिः शस्त्रत्यागो विहितः। यूरोपीय संघ संसद्भिः ब्रेक्जिट संधयः सम्मताः एवञ्च यूरोपीय संघात् ब्रिटेन देशो निष्क्रान्तः। कोरोना विषाणु कारणात् चीन देशे त्रयोदशाधिक द्विशत जनाः मृत्युं गताः, षट् सहस्र प्रायाश्च संक्रामिताः। विश्व स्वास्थ्य संघटनेन विषाणुरेषः वैश्विक स्वास्थ्याय आपातिको घोषितः। चीन यात्राम् अपवारयितुं भारत प्रशासनेन जनाः उद्बोधिताः। न्यूजीलैंड प्रवासावधौ भारतीय क्रिकेट दलेन रचितः इतिहासः, टी20 स्पर्धा श्रृंखलायां तृतीय स्पर्धां विजित्य भारतेन विदेशी भूमौ श्रृंखला जयो विहितः। मान्य मान्याः प्रेक्षक गणाः, अस्माकं भारत देशस्य गणतंत्र दिनानुषंगेण प्रतिवर्षं बहु मान्यन्ते राष्ट्रकृते राष्ट्रवासिनां च कृते अनुपमं भव्य दिव्य कृतित्वं आचरन्तौ जनाः। इदं च बहुमाननम् उद्गीर्यते पद्मालंकरण रूपं, पंके विकसितमपि पद्मपुष्पं यथा विमलं विशुद्धं सत् श्रेष्ठं परिकीर्त्यते, तथैव श्रेष्ठा चरितैः विभूषितानां मनुजानां कृते उपायनी क्रियन्ते पद्मालंकरणानि। पद्मालंकरणानि च अधिकृत्य सम्प्रति समवलोकयन्तु रोचकमेकं विवरणम्। भारतेन सदैव प्रखर मेधा मंडित जनाः विविधैः गौरवपूर्ण सम्मानैः सम्मान्यन्ते। अस्मिन्नेव क्रमे एषमो वर्षेपि भारत प्रशासनस्य गृहमन्त्रालयेन पद्मपुरस्काराः घोषिताः। एतेषु पुरस्कारेषु 7 पद्मविभूषणानि, 16 पद्मभूषणानि, 18 पद्मश्री बहुमानानि च घोषितानि। एतेषु पुरस्कारेषु संस्कृतसंस्कृत्योः पुरोधसां सम्माननं विशेष महत्वाधायकम्। कर्णाटके सुप्रसिद्ध पेजावर मठस्य आध्यात्मिक गुरुः द्वैत वेदान्तस्य पुरोधा पूर्णप्रज्ञा विद्यापीठ प्रतिष्ठानस्य संस्थापकः श्री श्री विश्वेशतीर्थ स्वामी वर्यः मरणोत्तरं पद्मविभूषण सम्मानेन सभाजयिष्यते। संस्कृतस्य अनेक स्तोत्राणां मधुर गायकः, खयाल ठुमरी भजन दादरा कजरी चैति चेति विविध गीत प्रकाराणां गानाय ख्यातनामा वाराणसेयः प्रमुख गायकः पंडितः छन्नूलाल मिश्रश्चापि पद्मविभूषणालंकरणेन अलंकरिष्यते। पद्मश्री हि पुरस्कार सूच्याम् एका विशिष्टा वैदेशिक महिलापि समाविशति। इयं हि ब्राजील देशीया, रियो डी जेनेरो नगरवास्तव्या ग्लोरिया आरियेरा। सा हि अस्मिन् वर्षे साहित्य शिक्षा क्षेत्राय पद्मश्रीः सम्मानेन सभाजयिष्यते। संस्कृत साधिका ग्लोरिया आरियेरा ब्राजील देशे विद्या मन्दिरमपि संस्थापितवती, तत्र च अनया वेदान्तस्य प्रचारो विधीयते। ग्लोरिया आरियेरा 74-21 शततमे वर्षे स्वामिनः चिन्मयानन्दस्य निमन्त्रणम् अधिकृत्य भारतम् आगतासीत्। संस्कृत पत्रकारिता क्षेत्रे हर्षावहोऽयं विषयो यत् ऐषमो वर्षे साहित्य शिक्षा पत्रकारिता क्षेत्रे कर्णाटकीय दम्पती श्री के वी सम्पत्कुमारः विदुषी जयलक्ष्मी के एस च पद्मश्रीः इति समलंकरणेन समलंकरिष्येते। इमौ उभावपि मैसूरुतः सुधर्माख्यं दैनिकं संस्कृतवार्तापत्रं प्रकाशयतः। अस्मिन् वर्षे सुधर्मापत्रस्य 50 वर्षाणि प्रपूर्यन्ते। तेलंगानायाः संस्कृतमनीषी 84-वर्षीयः महामहोपाध्यायः श्रीभाष्यं विजयसारथी पद्मश्रिया सभाजयिष्यते।
तत्रैव उत्तराखण्डवास्तव्यः बौद्धदर्शनस्य अमेरिकीयलेखकः रॉबर्ट थुर्मनः साहित्यशिक्षाक्षेत्रे योगदानार्थं पद्मश्रीः इति सम्मानेन समानयिष्यते। अमुना हार्वर्ड विश्वविद्यालयतः संस्कृतभाषायां विद्यावारिधि रित्युपाधिरधिगतः सममेव च अद्वैतशिक्षासम्बद्धानां विमलकीर्तिनिर्देशनस्तूत्राणाम् आङ्ग्लभाषायां अनुवादोऽपि विहितोऽस्ति। सम्पूर्णानन्द संस्कृत विश्वविद्यालयस्य कुलपतिचरः साहित्याकादेम्या पुरस्कृतः त्रिवेणी कविरूपेण प्रख्यातः हिमाचलप्रदेशस्य संस्कृतमहाकविः महामहोपाध्यायः आचार्यः अभिराजराजेन्द्रमिश्रः अपि ऐषमो वर्षे पद्मश्रिया समलङ्करिष्यते। कर्तृत्वकीर्तिवतां कवनकारकं संस्कृतेन च संस्कृतं सत्प्रेरकमिव प्रातीयत वृत्तमेतत् सुनील। सत्यप्रिये सत्पुरुषाणां सतोऽनुसन्धानपराणां च वचो निःसृतैः पावनीकृतास्ति इयम् अस्मदीया देवगिरा संस्कृतभाषा। एनां च साङ्गोपाङ्गम् अधीत्य नानाविधम् अवधानित्वम् आत्मसात् कुर्वन्ति विद्याविचक्षणाः। संस्कृतवाङ्मये च सुप्रतिष्ठितास्ति अवधानित्वपरम्परा, यथा नाम अष्टावधानित्वं शतावधानित्वम् इति। अस्यामेव अवधानित्वविधायां पारङ्गतः विविधविद्याविधाविभूषितः नानासम्मानसमलङ्कृतश्च विद्वदुत्तमः एकः अभ्यागतोऽस्ति अद्यात्र। अवधानकलाकौशलत्वात् स्वदेशे विदेशे च लब्धप्रतिष्ठः डाक्टर् आर् गणेशः विभूषयति अद्य अस्माकीनं त्रिज्या प्रभागं, तदीयां च अवधानित्वसाधनां वैशद्येन परिचाययितुं कृतयत्नोऽस्ति अस्मदीयः सहयोगी युवराजो भट्टराय। नमो नमः। अद्य अस्माभिः सम्भाषणार्थं समुपस्थितो वर्तते अवधानपरम्परा संवाहकः बहुभाषाकोविदः साहित्यसौहित्यसमुर्जितमेधामण्डितः श्रीमान् आर् गणेशवर्यः। महोदय, भवताम् अस्मिन् वार्तावली कार्यक्रमे स्वागतं व्याहरामि। धन्योऽस्मि, नमस्काराः। वार्तावलीवीक्षकेभ्यः सादरं प्रणामान् व्याहरामि। आचार्य, आदौ अहं ज्ञातुमेहे यत् कर्णाटकीयो भवान्, संस्कृतेन सह भवतः कीदृशः सम्बन्धः, आधुनिके अस्मिन् युगे संस्कृतं कथं परिभावनीयम् अस्माभिः? वस्तुतः सर्वे वयं भारतीयाः संस्कृतेन सम्बद्धा एव। सर्वास्वपि भारतीयभाषासु संस्कृतस्य सामर्थ्यं, संस्कृतस्य योगदानं सर्वं जागर्ति। एवं सर्वास्वपि भाषासु समृद्धरूपेण संस्कृतस्य न केवलं शब्दाः, न केवलं वाक्यविन्यासाः, न केवलं विचाराः, न केवलं कथाः, काव्यानि सर्वाणि अपि सन्ति। किं बहुना संस्कृतस्य संस्कृतिरेव सर्वास्वपि भारतीयभाषासु जागर्ति। एवं तदर्थं चिन्ता एव नास्ति, अहं कर्णाटकस्याम्, अन्यः द्रविडस्यात्, अपरः गुजरातीयस्यात्, सर्वेष्वपि संस्कृतं जीवधातुरूपेण प्रवहति। एवं दुग्धे घृतमिव संस्कृतं परिव्याप्तम्, तिलेषु तैलं, दधिनीव सर्पिषः इत्याहुः आगमाः, तथा संस्कृतञ्च अस्मासु रक्तधातुरूपेण अनुस्यूतमस्ति। आचार्य, भवान् इण्डियन् इन्स्टिट्यूट् आफ् सैन्स् इति संस्थाने आभियान्त्रिकीं विद्याम् अधीतवान्, पुनः संस्कृतम् अध्येतुं कथम् आगतवान्, ततश्च तत्र मेटर्लजि इति मेटर्लजि शास्त्रमस्ति, लोहशास्त्रं, तत् धातुविज्ञानं, धातुविज्ञानं प्राचीनं यत् धातुविज्ञानमस्ति तेन सह कथं साम्यं भवेत्? वच्मि, मम तु संस्कृतस्य सम्पर्कः बाल्यादेव आसीत्। एवं बहवः मन्यन्ते संस्कृतस्य अभ्यासो नाम प्रत्येकविषयः इति, पितृचरणानां सविधे, मातुस्सविधे यदा स्तोत्राणि, गीतानि वयं गायामः, अनुदिनं रामायणकथां, महाभारतकथाम् एतादीन् सर्वाणि आकर्ण्य तदनुरोधेन नाटकेषु वा क्रीडासु वा व्यापारयामः, तत्सर्वमपि संस्कृताध्ययनमेव परोक्षरूपेण भवति। मम कन्नडभाषाध्ययनं नाम संस्कृताध्ययनरूपेणैव आसीत्। प्रौढकन्नडकाव्यानि सर्वाण्यपि संस्कृतमयान्येव भवन्ति। तस्मात्
मम बाल्यादारभ्य संस्कृतम् आसीत्। एवं विज्ञानतन्त्रज्ञानादीनां व्यासङ्गः तदनन्तरं प्राप्तः, तदर्थं तत्परित्यज्य अत्र गमनम् इति नासीदेव, आधारश्रुतिरूपेण एषा आसीदेव। तदनन्तरं भवता पृष्टं लोहविज्ञाने वा धातुविज्ञाने संस्कृतस्य परम्परा कीदृशी आसीत् इति, अत्यन्तं मौलिकविषयः तत्र वर्तन्ते प्राचीनभारते। भवन्तः दिल्लीनगरस्थाः, समीपे एव मेहरूलि नाम मिहिरावली समीपे चन्द्रगुप्तविक्रमादित्यस्य विजयस्तम्भः विद्यते, विष्णुविजयस्तम्भः इति कथयन्ति। इदानीमपि अविकारिरूपेण अक्षतरूपेण विद्यते स स्तम्भः। तत्र ज्ञायते कथं वा आसीत् इति अनुमातुं शक्यम्, अनुमानरूपेण अस्माभिर्ज्ञातुं शक्यते। तदर्थं बहवः सन्ति, न केवलं ग्रन्थेषु, रसरत्नसमुच्चयादीनां ग्रन्थेषु, परन्तु आदिवासिनां जीवनेपि। मध्यप्रदेशस्य बस्तरे ये आदिवासिनः विद्यन्ते तेषां लोहनिर्माणकलायां भारतीया प्रज्ञा वर्तते। एवं किं बहुना वूड् स्टील् इति पाश्चात्यलोकेषु प्रसिद्धा वर्तते, कर्पूरस्य प्रकारः, लोहस्य कृष्णायसस् प्रकारः। उक्कु इति कन्नडभाषायां, तेलुगु तमिळ्भाषायामपि वर्तते। स्टील् इति विद्यमानस्य लोहविशेषस्य संवादरूपेण पदं, तदेव पदं वूड्स् इति। पूर्वमेव ज्ञायते 18th century सैन्स् अण्ड् टेक्नालजि इन् 18th century इण्डिया इति पुस्तकमेकं धर्मपाल् इत्याख्येन गान्धिवादिना विदुषा एवं प्रकाशितं। तत्र बेस्ट् क्वालिटि आफ् स्टील् प्रोड्यूस्ड् इन् यूरोप् was inferior to inferior quality of steel produced in south india before 18th century iti likhati kim nama avadhanam haan bhavan satavadhani iti visrutah katham sakala bhavata adigata haan swarasyakaram idam tatra tavat avadhanam nama yatha alankarika varenyah vamanah purameva praha chitta ekagram avadhanam iti evam avadhanam nama chittasya vyavasthita rupena ekagrikaranam परन्तु कलात्वप्रापणे तत्र विनोदः स्यात्, विकासः स्यात्। एवं चित्तैकाग्र्यपूर्वकम् आशुरूपेण गद्यपद्यानां निर्माणं, नूतनसाहित्यस्य रचना एवं सर्वं जागर्ति चेत् अवधानं कलारूपं धरति। तस्मात् अवधानम् एकं सर्वेषाम् आवश्यकं, मौल्यमेव, जीवनमौल्यमेव, कान्सन्ट्रेशन् इति। परन्तु अवधानकला या काचित् विशिष्टा अपरा एव। तत्र साहित्यस्य, साहित्यावधानमिति अत्यन्तं प्रथितं, सङ्गीतावधानं, नृत्यावधानम् एवं विविधप्रकारश्च भवन्ति। एवम् आचार्य, भवान् स्वकीय अवधानपरम्पराविषये किमपि प्रतिपादयतु। आम्, साहित्यावधानम् अत्यन्तं प्राचीनम्, अत्यन्तं रमणीयम्, अत्यन्तं प्रबुद्धञ्च। वात्स्यायनस्य कामसूत्रेष्वेव चतुष्षष्टिकलानां विनियोगसन्दर्भे यशोधरः स्वकीये व्याख्याने बहु रमणीयतया एवं चतुष्षष्टिकलानां मध्ये समस्यापूर्णे, क्रियाकल्पे अथवा म्लिच्छितविकल्पे, धारणामात्रके एवं बह्वीषु कलासु अवधानस्य बीजावापः कथम् इति निर्दिशति, ध्वनिरूपेण निर्दिशति। एवम् एवं जयमङ्गलव्याख्यायामपि ज्ञायते। तथा वेदावधानम् इति अष्टौ विकृतयः भवन्ति खलु वेदस्य, अष्टविकृतिपूर्वकं वेदस्य गानं, तन्नाम वेदस्य समग्रसाहित्यसंस्मरणं रक्षणरूपेण एकाधारा अपरा। एवम् एवम् उभयोः सम्मेलनेन राज्ञां सभासु विद्याविनोदरूपेण पूर्वं महाकवयः ये आगच्छन्ति स्म तेषां वाल्लभ्यं कवितायाम्, आशुकविता प्रावीण्यं च तथा सहसा समस्यापूरणे, दत्तपदीपरिहारे एवं चित्रकवितानिर्माणे भवन्ति स्म। तथा च चतुर्विधकविताः इति आसन्, आशु मधुरा चित्र विस्तर इति चतुर्विधरूपेण कविताः। आशुरीत्या कवनं, आशुकवनं, विस्तृतरीत्या काव्यकरणं महाकाव्यादीनां, मधुरं नाम खण्डकाव्यादीनां, चित्रं नाम यथा वर्णचित्राणि एकाक्षरं, द्व्यक्षरं, त्र्यक्षरं, गोमूत्रिका, बन्धचित्राणि यथा भवता उक्तं गोमूत्रिका, मुर्जा, खड्ग, चक्र इत्यादीनि। तन्त्रं गर्भकविता महा श्रद्धरा छन्दसि मन्दाक्रान्ता, मन्दाक्रान्ता छन्दसि मालिनी, एवं विभिन्नानां छन्दसां गर्भीकरणं तथा गतिचित्रम् इति सर्वतोभद्रं गतप्रत्यागतम्। एवम् एवं बहु प्रकाराणां चित्रकवितानामपि संयोगः भवति स्म। अस्तु आचार्य, एवं तु अवधानपरम्परा मन्ये दक्षिणभारते एव प्रचलति आधिक्येन, परं तत्रापि कर्णाटके परम्परेयं
कियती प्राचीना अस्ति कतिधा च असौ परम्परा तत्र प्रचलति कर्णाटकभाषायामेव इदानीम् उपलभ्यमानानाम् आधाराणां विलोकनेन ज्ञातुं शक्यते अत्यन्तं प्राचीन उल्लेखाः अवधानस्य एवम् अभिलेखेषु तथा च साहित्ये च वर्तते प्रायेण सहस्रं वर्षेभ्यः प्रागेव अवधानकला सुप्रतिष्ठिता आसीदिति ज्ञायते प्रायेण एकशतन्यूनसहस्रं वर्षेभ्यः प्राक् कविकामः इति कविरासीत् सः स्वकीयम् अष्टावधानकौशल्यं श्लोकेऽस्मिन् विदधाति यथा यसकं वित्तमतिप्रकाशमदनिन्नेनिं नाञ्चेटिनाल् दस्योळ् नाल्वर् कण्ठदोळ् बर्ये कब्बं पेळुम् इत्यादि पद्ये सः स्वकीयम् अवधान वाल्लभ्यं निरूपयति तथा च पूर्वमेव मल्लिदेवः इति अपरः अवधानी आसीत् एवमेव आन्ध्रप्रदेशेष्वपि आन्ध्रप्रदेशे तदनन्तरम् अवधानकलायाः परम्परां द्रष्टुमलम् एवं कर्णाटकान्ध्रयोः मध्ये बहुधा अवधानकला व्यापृता आसीत् प्राचीना कला कुत्रत्या अत्यन्तं प्राचीनोल्लेखाः कर्णाटके सन्ति कर्णाटके परन्तु अत्यन्तं व्यापकोल्लेखाः आन्ध्रप्रदेशे सन्ति तमिळ्नाडु प्रदेशे तमिळ्भाषायामपि अवधानकला वर्तते तथा च गुजरात् प्रदेशे जैनमुनीनामपि वर्तते परन्तु जैनमुनीनां तथा तमिळ्देशीयानां धारणप्रधाना अवधानकला अस्तु कविताप्रधाना अवधानकला तावत् कर्णाटकान्ध्रयोरेव अस्तु आचार्य किमपि अत्र नूतनत्वं पृच्छामि एवम् अधुना प्रचलति एव डिजिटल् इण्डिया इति अत्र सञ्जालीयभारतं वयं कर्तुम् इच्छामः सर्वमपि सञ्जाले स्यात् तदर्थं संस्कृतसाहित्यक्षेत्रे सामाजिकसञ्चारमाध्यमसञ्जालानाम् उत वा अन्तर्जालस्य कीदृशीं भूमिकां भवान् पश्यति अत्यन्तम् उत्तमा गतिः इति मन्ये एवं यद्यपि तत्र भवन्ति काश्चन हानयः एवं तथापि ताः गौणाः विशिष्य अन्तर्जालसम्बद्धतया देशविदेशेषु विद्यमानानां विदुषां समायोगः भवति छात्राः यत्र कुत्रापि स्युः तेभ्यः आचार्यैः पाठप्रवचनादिकानां सौकर्यं भवति सौविध्यञ्च भवति तथा च सर्वेषां ग्रन्थानाम् अत्यन्तं दुर्लभानामपि ग्रन्थानाम् अन्तर्जालमाध्यमेन प्राप्नोतुं शक्यं पूर्वम् अहमेव छात्रदशायां ग्रन्थमेकं द्रष्टुं वर्षान्तराणि प्रतीक्षां करोमि स्म परमिदानीं तथा नास्ति अङ्गुल्यग्रे सर्वमिदं विश्वं जागर्ति सर्वा च वाणी निखिला वाङ्मयरूपिणी इदानीम् अन्तर्जालस्था वर्तते तदर्थम् अध्ययनार्थं महदस्ति आनुकूल्यं किञ्च अध्येतुं समयः एव नास्ति विक्षिप्तं मनः सर्वत्र अनवधानरूपेण व्यस्तं व्यग्रं च चित्तं तस्मात् इदानीम् अवहितमनसा सर्वं द्रष्टव्यं तदा सर्वमिदम् आनुकूल्यं सौलभ्याव भवति देशस्य जगतः हिताय च प्रवर्तते एवम् अस्तु आचार्य अवधानपरम्परायाम् आशुकवित्वमपि समाविशति अवश्यम् आशुकवितया विना अवधानमेव नास्ति अहम् अत्र किमपि शब्दं प्रदाय भवते पद्यरचनम् अवश्यं कथयामि तदस्माकम् अनुदिनं कार्यम् एवं तर्हि अस्माकं कार्यक्रमः अस्ति वार्तावली वार्तावली इति पदं स्वीकृत्य भवान् श्लोकरचनं पद्यरचनं कुर्वन्तु अवश्यं वार्तावलीमेव आदौ स्वीकृत्य करिष्यामि एवं स्वागतं वार्तावली नवलसंस्कृतकल्पवल्ली वार्तावली नवलसंस्कृतकल्पवल्ली दिव्यार्षभारत सुसंस्कृति सत्त्वमूला दिव्यार्षभारत सुसंस्कृति सत्त्वमूला सत्त्वमूला दिक्काल विस्तृत विचार विनोद पुष्पा दिक्काल विस्तृत विचार विनोद पुष्पा विद्वन् मधुव्रत मुदे नितरां च कास्ति विद्वन् मधुव्रत मुदे नितरां च कास्ति अप्येकं वदामि श्लोकः इति पृष्टः भवता श्लोकमेव करिष्यामि अनुष्ठुप् छन्दस् छन्दोमाध्यमद्वारा नारदस्य मुनेः कार्यं व्यञ्जयन्तीव भारते नारदस्य मुनेः कार्यं व्यञ्जयन्तीव भारते वार्तावली चकास्त्येव वार्तावली चकास्त्येव नीरदानां नीरदानां पथेनिशं नीरदपथे आकाशमार्गे अन्तर्जालमाध्यमेन पूर्वं यदा महर्षिर्नारदः करोति स्म लोकानां समस्तानां वार्ताविनिमयं विनिमयनं तदिदं क्रियते वार्तावल्या इति दिव्यम् आचार्य अस्माभिः सह सम्भाषणार्थं भवता समयः कल्पितः तदर्थं भवते भूरि भूरि धन्यवादान् समर्पयामि धन्यवादाः अहं च अनुगृहीतोऽस्मि धन्यवादाः भवत्प्रीतये अहो
मन्त्रमुग्धा इव आसम् अहं डाक्टर् गणेशवर्यस्य अवधानित्वकलया। सुनील अतुल्यास्ति संस्कृतभाषा, तदासीवनाच्च मन्ये भाग्यवन्तो भवन्ति जनाः। सर्वार्थेन समीचीनोऽस्ति एषः संस्कृतस्तवः, दिनानुदिनं च अधिकाधिक लोकप्रियताभिमुखी इयं संस्कृतभाषा, नैकैः आश्रियते गीतानुवादकृतेऽपि। संकेतितास्ति भवता अत्र वार्तावलीया गीतानुवादस्पर्धा, तर्हि स्मारयामि दर्शकाः अस्मदीयं साम्प्रतिकं स्पर्धागीतम्, इदं चास्ति परिणीता चलचित्रगतं हिंदी भाषोपनिबद्धम्। दिल की जो बातें हैं, बातें जो दिल की हैं, दिल ही में रखना पिया। लब तो ना खोलूं मैं, खोलूं ना लब तो पर आंखों से सब कह दिया। पीयू बोले, पिया बोले, क्या ये बोले जानू ना, जिया डोले हाले हाले, क्यों ये डोले जानू ना। यथा च पूर्वं सूचितम्, अस्य गीतस्य वार्तावली नियमानुरूपाः संस्कृतानुवादाः भवद्भिः अत्र पट्टिकायां निर्दिष्ट दिनांकं यावत् अस्मभ्यं प्रेषणीयाः। प्रेषण संकेतः निर्णय ख्यापन तिथिश्चापि तत्रैव पट्टिकायां द्रष्टव्यौ। अस्मत् कृते प्रेरणा स्रोतो भूताः प्रिय प्रेक्षकाः, अंक प्रवर्तन पराः वयम् आपन्नाः अधुना प्रेरक प्रतिस्पन्दनानां प्रकाशन पदम्। वार्तावलीयाः विविध प्रक्रमाः सर्वदैव संस्तूयन्ते, संश्लाघ्यन्ते च भवदीयैः स्तुतिवचनैः। जनवरी मासिके पञ्चविंशे दिने वार्तावल्यां प्रस्तुतः पेन्ना मधुसूदनवर्यस्य साक्षात्कारः आस्माकीन सञ्जालपटलेषु प्रख्यातिम् अध्यगच्छत्। सत्यप्रिये, अमुमेव संवादम् अधिकृत्य श्लाघापुरस्सरं कोच्चितः वार्तावली दर्शकः एन् रमेशः संस्तौति क्रीडायाः विषये वार्तावल्यां संस्कृतभाषायां वार्ता प्रसारणं करोतु। टेनिस् क्रीडा नाना देशेषु प्रसिद्धा, अतः टेनिस् क्रीडायाः विषये अपि संस्कृतभाषायां चर्चा भवतु। रमेश महोदय, भवदीयोऽयं विचारः उत्तमः, आयत्यां च यथावसरम् अवश्यं प्रयतिष्यते एतत् सन्दर्भे। साधुवादाः सन्तु। प्रियदर्शकाः, वार्तावलीगणेषु भवदीया स्नेहानुग्रहवृष्टिः अव्यवहिता वर्तेत इत्यस्ति अस्मदीया सम्प्रार्थना। अंक प्रस्तुतिः चेयम् अधुना उपागतास्ति, अर्धहोरावधेः अवसानपदम्। तर्हि भारतीय वैविध्य विवर्धकं, प्रदेशेतिहास वैदग्ध्य निरूपकं च रंजन बेजबरुवा द्वारा अनूदित गीतमेकं प्रस्तूय विरमामो वयम्। शुभं भवतु, नमो नमः। आत्मना देश सुभना सुफल श्रश्राव्यं सुवसकीमिदं देशो हि मम कीना। ओ सुमधु समीयं पृथिव्यां क्वापि प्राप्यं नोहि जन्मशनैरपि। ओहो जन्मादा माता सामा त्रीतीन मुखं भी भूयो